राजीवलोचनः श्रीमान् श्रीरामो रघुपुङ्गवः। रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः। अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः। जनार्दनो जितामित्रः परादैकप्रयोजनः। विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुतापनः। सर्वज्ञः सर्वदेवादिः शरण्यो वालिमर्दनः। ज्ञानभाव्यो परिच्छेद्यो वाग्मी सत्यव्रतः शुचिः। ज्ञानगम्यो दृढप्रज्ञः खरध्वंसी प्रतापवान्। द्युतिमानात्मवान् वीरो जितक्रोधोरिमर्दनः। विश्वरूपो विशालाक्षः प्रभुः परिवृढो दृढः। ईशः खड्गधरः श्रीमान् कौसलेयो नसूयकः। विपुलांसो महोरस्कः परमेष्ठी परायणः। सत्यव्रतः सत्यसन्धो गुरुः परमधार्मिकः। लोकज्ञो लोकवन्द्यश्च लोकात्मा लोककृत्परः। अनादिर्भगवान् सेव्यो जितमायो रघाद्वहः। रामो दयाकरो दक्षः सर्वज्ञः सर्वपावनः। ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः। सुन्दरः पीतवासाश्च सूत्रकारः पुरातनः। सौम्यो महर्षिः कोदण्डे सर्वज्ञः सर्वकोविदः। कविः सुग्रीववरदः सर्वपुण्याधिकप्रदः। भव्यो जितारिषड्वर्गो महोदारो घनाशनः। सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः। अकल्मषश्चतुर्बाहुः सर्वावासो दुरासदः। स्मितभाषी निवृत्तात्मा स्मृतिमान् वीर्यवान् प्रभुः। धीरो दान्तो घनश्यामः सर्वायुधविशारदः। अध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रजः। सर्वतीर्थमयः शूरः सर्वयज्ञफलप्रदः। यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः। वर्णाश्रमकरो वर्णे शत्रुजित् पुरुषोत्तमः। विभीषणप्रतिष्ठात्मा परमात्मा परात्परः। प्रमाणभूतो दुग्नेयः पूर्णः परपुरञ्जयः। अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः। गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः। अभिवन्द्यो महाकायो विश्वकर्मा विशारदः। विनीतात्मा वीतरागस्तपस्वी सोजनेश्वरः। कल्याणप्रकृतिः कल्पः सर्वेशः सर्वकामदः। अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः। लोकाध्यक्षो महामायो विभीषणवरप्रदः। आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः। भ्राजिष्णुः सहनो भोक्ता सत्यवादी बहुश्रुतः। सुखदः कारणं कर्ता भवबन्धविमोचनः। देवचूडामनिर्णेता ब्रह्मण्यो ब्रह्मवर्धनः। संसारोत्तारको रामः सर्वदुःखविमोक्षकृत्। विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वधृक्। नित्यो नियतकल्याणः सीताशोकविनाशकृत्। काकुत्सः पुण्डरीकाक्षो विश्वामित्रभयपः। मरीचमथनो रामो विराधवधपण्डितः। दुःस्वप्ननाशनो रम्यः किरीटी त्रिदशाधिपः। महाधनुर्महाकायो भीमो भीमपराक्रमः। तत्त्वस्वरूपी तत्त्वज्ञस्तत्त्ववादी सुविक्रमः। भूतात्मा भूतकृत्स्वामी कालज्ञानी महापटुः। अनिर्विण्णो गुणग्राही निष्कलङ्कः कलङ्कः। स्वभावभद्रः शत्रुघ्नः केशवस्थानुरीश्वरः। भूतादिशम्भुरादित्यस्थविष्ठः शाश्वतो ध्रुवः। कवची कुण्डले चक्रे खड्गे भक्तजनप्रियः। अमृत्युजन्मरहितः सर्वजित् सर्वगोचरः। अनुत्तमो प्रमेयात्मा सर्वादिर्गुणसागरः। समः समात्मा समगो जटामकुटमण्डितः। अजेयः सर्वभूतात्मा विश्वक्सेनो महातपः। लोकाध्यक्षो महाबाहुरमृतो वेदवित्तमः। सहिष्णु सद्गतिः शास्ता विश्वयोनिर्महाद्युतिः। अतीन्द्र उचितः प्रांसुरूपेन्द्रो वामनो बली। धनुर्वेदो विधाता च ब्रह्मा विष्णुश्च शङ्करः। हंसो मरीचिर्गोविन्दो रत्नगर्भो महामतिः। व्यासो वाचस्पतिः सर्वदर्पितासुरमर्दनः। जानकी वल्लभः पूज्यः प्रकटप्रीतिवर्धनः। सम्भवोतीन्द्रियो वेद्यो नित्येशो जाम्बवत्प्रभुः। मदनो मथनो व्यापी विश्वरूपो निरञ्जनः। नारायणोऽग्रणिः साधुज्जटायुप्रीतिवर्धनः। नैकरूपो जगन्नाथः सुरकार्यहितः स्वभू। जितक्रोधो जितारातिः प्लवगाधिपराज्यदः। वसुदः सुभुजो नैकमायो भव्यप्रमोदनः। चण्डासुः सिद्धिदः कल्पः शरणागतवत्सलः। अगदो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः। सौमित्रिवत्सलो धुर्यो व्यक्ताव्यक्तस्वरूपधृत्। वसिष्ठो ग्रामणि श्रीमननुकूलः प्रियंवदः। अतुलः सात्विको धीरः शरासनविशारदः। ज्येष्ठः सर्वगुणोपेतः शक्तिमांस्ताटकान्तकः। वैकुण्ठः प्राणिनां प्राणः कमठः कमलापतिः। गोवर्धनधरो मत्स्यरूपः कारुण्यसागरः। कुम्भकर्णप्रभेत्ता च गोपी गोपालसंवृतः। मायावी व्यापको व्यापी रेणुकेयबलापहः। पिनाकमथनो वन्द्यः समर्थो गरुडध्वजः। लोकत्रयाश्रयो लोकचरितो भरताग्रजः। श्रीधरः सद्गतिर्लोकसाक्षी नारायणो भुतः। मनोवेगी मनोरूपी पूर्णः पुरुषपुङ्गवः। यदुश्रेष्ठो यदुपतिर्भूतावासः सुविक्रमः। तेजोधरो धराधारश्चतुर्मूर्तिर्महानिधिः। चाणूरमर्दनो दिव्यः शान्तो भरतवन्दितः। शब्दातिगो गभीरात्मा कोमलाङ्गः प्रजागरः। लोकगर्भः शेषसायी क्षीराब्धिनिलयो मलः। आत्मयोनिरदीनात्मा सहस्राक्षः सहस्रपात्। अमृतांशुर्महागर्भो निवृत्तविषयस्पृहः। त्रिकालज्ञो मुनिः साक्षी विहाय सगतिः कृती। पर्जन्यः कुमुदो भूतावासः कमललोचनः। श्रीवत्सवक्षा श्रीवासो वीरः लक्ष्मणाग्रजः। लोकाभिरामो लोकारिमर्दनः सेवकप्रियः। सनातनतमो मेघश्यामलो राक्षसान्तकृत्। दिव्यायुधधरः श्रीमानप्रमेयो जितेन्द्रियः। भूदेववन्द्यो जनकप्रियकृत्प्रपितामहः। उत्तमः सात्विकः सत्यः सत्यसन्धस्त्रिविक्रमः। सुव्रतः सुलभः सूक्ष्मः सघोषः सुखदः सुधी। दामोदरोच्युतः साङ्गी वामनो मधुराधिपः। देवकीनन्दनः सौरिः शूरः कैटभमर्दनः। सप्ततालप्रभेता च मित्रवंशप्रवर्धनः। कालस्वरूपी कालात्मा कालः कल्याणदः कविः। संवत्सरः ऋतुः पक्षो ह्यवनं दिवसो युगः। स्तव्यो विविक्तो निर्लेपः सर्वव्यापी निराकुलः। अनादिनिधनः सर्वलोकपूज्यो निरामयः। रसो रसज्ञः सारज्ञो लोकसारो रसात्मकः। सर्वदुःखातिगो विद्या राशिः परमगोचरः। शेषो विशेषो विगतकल्मषो रघुनायकः। वर्णश्रेष्ठो वर्णवाह्यो वर्ण्यो वर्ण्यगुणोज्ज्वलः। कर्मसाक्ष्यमरश्रेष्ठो देवदेवः सुखप्रदः। देवाधिदेवो देवर्षिर्देवासुरनमस्कृतः। सर्वदेवमयश्चक्रे सान्यपाणि रघुत्तमः। मनोबुद्धिरहङ्कारः प्रकृतिः पुरुषो व्ययः। अहल्या पावनः स्वामी पितृभक्तो वरप्रदः। न्यायो न्यायेन श्रीमान्नयो नगधरो ध्रुवः। लक्ष्मी विश्वम्भरा भर्ता देवेन्द्रो बलिमर्दनः। वाणारिमर्दनो यज्वानुत्तमो मुनिसेवितः। देवाग्रणिः शिवध्यानतत्परः परमः परः। सामगेयः प्रियो क्रूरः पुण्यकीर्तिः सुलोचनः। पुण्यः पुण्याधिकः पूर्वः पूर्णः पूरयिता रविः। जटिलः कल्मषध्वान्तप्रभञ्जनविभावसुः। अव्यक्तलक्षणो व्यक्तो दशास्य द्वीपकेसरी। कलानिधिः कलानाथो कमलानन्दवर्धनः। जयी जितारिः सर्वादिः समनो भवभञ्जनः। अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोत्तमः। आसुः सप्तपतिः सप्तगोचरो रञ्जनो रघुः। निःसप्तः प्रणवो माली स्थूलः सूक्ष्मो विलक्षणः। आत्मयोनिरयो निश्चा सप्तजिह्वः सहस्रपात्। सनातनतमस्रग्वीपेशलोजविनाम्बरः। शक्तिमान् शङ्खभृन्नाथः गदा पद्मरथाङ्गभृत्। निरीहो निर्विकल्पश्चाचिद्रूपो वीतसाध्वसः। शताननः सहस्राक्षा शतमूर्तिखदप्रभः। हृत्पुण्डरीकशयनः कठिनो द्रव एव च। उग्रो ग्रहपतिः श्रीमान् समर्थो नद्धनाशनः। अधर्मशत्रो रक्षोज्ञः पुरुहूतः पुरुष्टुतः। ब्रह्मगर्भो।